शीतलां देवी स्तुति। वंदेहं शीतलां देवी रासभस्तां दिगंबरा मार्जिनी कलशोपेरा शूर्पालं कृत मस्तका वंदेहं शीतलां देवी सर्वरोग भयापहा यामासाद्य निवर्तेत विस्फोटक भयं महत् शीतले शीतले चेति यो ब्रूयाद्दाह पीडित विस्फोटक भयं घोरं क्षिप्रम तस्य प्रणश्यति यस्त्वामुदग मध्ये तु ध्यात्वा संभुजये नर विस्फोटक भयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूदिगंधयुतस्य च प्रनष्ट चक्षुष पुंस त्वामाहुर्जीवनौषधम् शीतले तनुजान् रोगान् नृणां हरसि दुस्त्यजान् विस्फोटक वितीर्णानां त्वमेकामृतवर्षिणी गलगण्डग्रहारोग ये चान्ये दारुणां नृणां त्वदनुध्यानमन्त्रेण शीतले यान्ति संक्षयम् न मन्त्रो नौषधं तस्य पापरोगस्य विद्यते त्वमेकां शीतले धात्रीम् नान्यां पश्यामि देवतां मृणालतन्दुसदृशी नाभिहृन्मध्य संस्थिता यस्त्वां संचिन्तये देवि तस्य मृत्युर्न जायते शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। वंदेहं शीतलां देवीं रासभस्तां दिगंबरा मार्जिनी कलशोपेरा शूर्पालं कृत मस्तका वंदेहं शीतलां देवीं सर्वरोग भयापहा यामासाद्य निवर्तेत विस्फोटक भयं महत् शीतले शीतले चेति यो ब्रूयाद्दाह पीडित विस्फोटक भयं घोरं
क्षिप्रम तस्य प्रणश्यति यस्त्वामुदगमध्ये तु ध्यात्वा सम्पूजयेन्नर विस्फोडगभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूदिगन्धयुतस्य च प्रनष्ट चक्षुषपुंस त्वामाहुर्जीवनौषधम् शीतले तनुजान् रोगान् नृणां हरसि दुस्त्यजान् विस्फोडगवितीर्णानां त्वमेकामृतवर्षिणी गलगण्डग्रहारोग ये चान्ये दारुणां नृणां त्वदनुध्यानमन्त्रेण शीतले यान्ति संक्षयम् न मन्द्रो नौषधं तस्य पापरोगस्य विद्यते त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्दुसदृशी नाभिहृन्मध्य संस्थिता यस्त्वां संचिन्तये देवि तस्य मृत्युर्न जायते शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः वन्देहं शीतलां देवीं रासभस्तां दिगंबरा मार्जिनी कलशोपेरा शूर्पालं कृत मस्तका वन्देहं शीतलां देवीं सर्वरोगभयापहा यामासाद्य निवर्तेत विस्फोडगभयं महत् शीतले शीतले चेति यो ब्रूयाद्दाहपीडित विस्फोडगभयं घोरम् क्षिप्रं तस्य प्रणश्यति यस्त्वामुदगमध्ये तु ध्यात्वा सम्पूजयेन्नर विस्फोडगभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूदिगन्धयुतस्य च प्रनष्ट चक्षुषपुंस त्वामाहुर्जीवनौषधम् शीतले तनुजान् रोगान् नृणां हरसि दुस्त्यजान् विस्फोडगवितीर्णानां त्वमेकामृतवर्षिणी गलगण्डग्रहारोग ये चान्ये दारुणां नृणां त्वदनुध्यानमन्त्रेण शीतले यान्ति संक्षयम् न मन्द्रो नौषधं तस्य पापरोगस्य विद्यते
त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्दु सदृशी नाभिहृन्मध्य संस्थिता यस्त्वां संचिन्तये देवि तस्य मृत्युर्न जायते शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। शीतलां देवी स्तुति। वन्देहं शीतलां देवीं रासभस्तां दिगंबरा मार्जिनी कलशोपेरा शूर्पालं कृत मस्तका वन्देहं शीतलां देवीं सर्वरोग भयापगा यामासाद्य निवर्तेत विस्फोडग भयं महत् शीतले शीतले चेति यो ब्रूयाद्दाह पीडित विस्फोडग भयं घोरं क्षिप्रं तस्य प्रणश्यति यस्त्वामुदगमध्ये तु ध्यात्वा सम्पूजये नर विस्फोडगभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूदिगन्धयुतस्य च प्रनष्ट चक्षुष पुंस त्वामाहुर्जीवनौषधम् शीतले तनुजान् रोगान् नृणां हरसि दुस्त्यजान् विस्फोडगवितीर्णानां त्वमेकामृतवर्षिणी गलगण्डग्रहारोग ये चान्ये दारुणां नृणां त्वदनुध्यानमन्त्रेण शीतले यान्ति संक्षयम् न मन्त्रो नौषधं तस्य पापरोगस्य विद्यते त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्दु सदृशी नाभिहृन्मध्य संस्थिता यस्त्वां संचिन्तये देवि तस्य मृत्युर्न जायते शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। वन्देहं शीतलां देवीं
रासभस्तां दिगंबरा मार्जिनी कलशोपेरा शूर्पालं कृत मस्तगा वंदेहं शीतलां देवीं सर्वरोग भयापगा यामासाद्य निवर्तेत विस्फोडग भयं महत् शीतले चेति यो ब्रूयाद्दाह पीडित विस्फोडग भयं घोरं क्षिप्रं तस्य प्रणश्यति यस्त्वामुदग मध्ये तु ध्यात्वा संभुजये नर विस्फोडग भयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूदिगंधयुतस्य च प्रनष्ट चक्षुष पुंस त्वामाहुर्जीवनौषधम् शीतले तनुजान् रोगान् नृणां हरसि दुस्त्यजान् विस्फोडग वितीर्णानां त्वमेकामृतवर्षिणी गलगण्डग्रहारोगा ये चान्ये दारुणां नृणां त्वदनुध्यानमन्त्रेण शीतले यान्ति संक्षयम् न मन्द्रो नौषधं तस्य पापरोगस्य विद्यते त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्दुसदृशी नाभिहृन्मध्य संस्थिता यस्त्वां संचिन्तये देवि तस्य मृत्युर्न जायते शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। शीतलां देवी स्तुति। वन्देहं शीतलां देवीं रासभस्तां दिगंबरा मार्जिनी कलशोपेरा शूर्पालं कृत मस्तगा वन्देहं शीतलां देवीं सर्वरोग भयापगा यामासाद्य निवर्तेत विस्फोडग भयं महत् शीतले चेति यो ब्रूयाद्दाह पीडित विस्फोडग भयं घोरं क्षिप्रं तस्य प्रणश्यति यस्त्वामुदग मध्ये तु ध्यात्वा संभुजये नर विस्फोडग भयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य
पूदिगंधयुतस्य च प्रनष्ट चक्षुष पुंस त्वामाहुर्जीवनौषधम्। शीतले तनुजान् रोगान् मृणां हरसि दुस्त्यजान् विस्फोडग वितीर्णानां त्वमेकामृतवर्षिणी। गलगण्डग्रहारोग ये चान्ये दारुणां नृणां त्वदनुध्यानमन्त्रेण शीतले यान्ति संक्षयम्। न मन्त्रो नौषधं तस्य पापरोगस्य विद्यते। त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवतां। मृणालतन्दुसदृशी नाभिहृन्मध्य संस्थिता